अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। नवदिल्लीस्थ रेलस्थानके जनसम्मर्दसम्भ्रमस्थितेः पश्चात् साम्प्रतं स्थितिः भद्रायते। प्रशासनपक्षतः एतत् कारणान्वीक्षणाय आदेशः। तावत् जनसम्मर्दसम्भ्रमवशात् 15 जनानां दुःखद मृत्योः सूचना। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्लीस्थे भारत मंडपे भारत टेक्स एक्सपो इत्याख्य प्रदर्शन्यां भवेत् सम्मिलितः। संबद्धोद्योग संवर्धनाय प्रधानमंत्री प्रदद्यात् मंत्रविशेषम्। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या अद्य नवदिल्ल्याम् ऐषमः आदिमहोत्सवस्य कुर्यात् समुद्घाटनं। जनजातीय समुदायस्य शक्तीकरणम् उद्दिश्य अस्ति उत्सव विशेषः एषः। दिल्ल्यां नवप्रशासनं संघटयितुं सर्वथा तत्परता दृश्यमाना। भाजपा इत्येतत् दलं पर्यवेक्षकाणां नाम्नां कुर्यात् समुद्घोषणाम्। यूक्रेन संघर्ष विषयं समालक्ष्य रशिया संयुक्त राज्य अमेरिका देशयोः मिथः सऊदी अरेबिया इत्यत्र स्यात् संवादः। यूक्रेन पक्षतः उक्तं गतं संवादार्थम् आमन्त्रणं न हि रणनीतिक सहभागिभिः सह परामर्शात् परमेव स्यात् संवादः इति। साम्प्रतं वार्ताः विस्तृतीकृताः। नवदिल्लीस्थ रेलस्थानके निशीथकाले जनसम्मर्दसम्भ्रमस्थितिः जाता। अथ एतस्मात् कारणात् तत्र स्थितिः अनियन्त्रणे अपि जाता। यद्यपि साम्प्रतं तत्र सुरक्षास्थितिः दृढा कृता अस्ति। समग्रतः साम्प्रतं नवदिल्लीस्थ रेलस्थानकतः यातायातव्यवस्था भद्रा जाता अस्ति। तावत् प्रशासनपक्षतः एतत् कारणान्वीक्षणाय आदेशः प्रदत्तः अस्ति। एतन्मध्ये जनसम्मर्दसम्भ्रमवशात् 15 जनाः हताः अथ अन्ये आहताः इति संसूच्यते। प्रधानमंत्री नरेंद्र मोदी ET नाउ ग्लोबल बिजनेस समिट इत्येतत् सम्मेलनं सम्बोधितवान्। अत्रावसरे प्रधानमंत्री उक्तवान् यत् विगत कतिपयवर्षेषु भारतं प्रति विश्वस्य दृष्टिः परिवर्तिता। एतस्मिन् समये भारतं वैश्विकस्तरे दृढतया सह स्वोपस्थितिं दर्शयति। आज दुनिया के बड़े देश हो, दुनिया के बड़े मंच हो, भारत को लेकर जिस विश्वास से भरे हुए हैं ये पहले कभी नहीं था। ये पेरिस में AI एक्शन समिट के दौरान हुए डिस्कशन में भी रिफ्लेक्ट हुआ है। आज भारत ग्लोबल फ्यूचर से जुड़े विमर्श के सेंटर में है और कुछ चीजों में उसे लीड भी कर रहा है। प्रधानमंत्री भारतस्य संवर्धितार्थव्यवस्थायाः वैशिष्ट्यं प्रकाशितवान्। तेन स्पष्टीकृतं यत् कतिपयवर्षेषु एव भारतस्य अर्थव्यवस्था विश्वस्य तृतीय बृहदार्थव्यवस्थायाः रूपेण समक्षम् आगमिष्यति इति। तावत् प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्लीस्थे भारतमण्डपे भारत टेक्स एक्सपो इत्याख्य प्रदर्शन्याम् अपि सम्मिलितः भवेत्। तथा सम्बद्धोद्योगसंवर्धनाय असौ अत्र मन्त्रविशेषमपि प्रदद्यात्। नवदिल्लीस्थे मेजर ध्यानचंद क्रीडाङ्गणे फेब्रुवरी मासस्य 16 दिनाङ्कात् अर्थात् अद्य प्रभृति 24 दिनाङ्कं यावत् आदिमहोत्सवस्य समायोजनम् अनुष्ठीयेत। महोत्सवस्य एतस्य समुद्घाटनम् अद्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या कुर्यात्। ऐषमः महोत्सवे एतस्मिन् प्रायः 250 संख्याकानाम् आपणानां व्यवस्थापनं दृष्टिगतं स्यात्, यत्र 25 फलकानि साक्षात् जैवोत्पादसम्बद्धानि भवेयुः। एतेन सहैव ध्यातव्यतथ्यमेतदपि यदत्र आदिमहोत्सवे श्रीलङ्का इंडोनेशिया इत्येतयोः देशयोः अपि आदिवासी समुदायस्य जनाः सम्मिलिताः भवेयुः। दिल्ल्याम् आम आदमी पार्टी इत्येतस्य दलस्य 3 पार्षदाः भारतीय जनता पार्टी इति दले सम्मिलिताः भवन्। भारतीय जनता पार्टी इति दले सम्मिलितेषु पार्षदेषु एंड्रूज गंज इत्यस्य
पार्षदपदासीना अनीता बसोया इत्येषा आर्केपुरम् इत्यस्य पार्षदः धर्मवीरः चपराना इत्यस्य पार्षदः निखिलः च भाजपेति दलस्य प्रदेशाध्यक्षः वीरेन्द्र सचदेवा इत्यसौ एतेषां पार्षदानां सम्मेलनं कारितवान्। एतदतिरिच्य आम आदमी पार्टी इत्येतस्य दलस्य 4 अन्ये नेतारः अपि भाजपेति दलस्य सदस्यतां गृहीतवन्तः। अत्रावसरे भाजपेति दलस्य प्रदेशाध्यक्षः वीरेन्द्र सचदेवा इत्यसौ उक्तवान् यत् आम आदमी पार्टी इत्येतस्य प्रशासनस्य सर्वेभ्यः भ्रष्टकार्याचरणेषु संलग्नेभ्यः जनेभ्यः दण्डविधानं भविष्यति इति। सरकार के जितने भी पाप हैं उन पापों का अंत भी होना है और उन पापों की सजा भी मिलनी है। वो चाहे शीश महल हो, चाहे शराब का घोटाला हो, चाहे जल बोर्ड हो, या पैनिक बटन घोटाला हो, या राशन कार्ड का हो, या स्कूल का हो, या मोहल्ला क्लिनिक का हो। हर वो व्यक्ति जिसने दिल्ली को लूटने का काम किया है, एक एक पाई को वसूला जाएगा और दोषियों को बख्शा नहीं जाएगा। ये सीधा सीधा संदेश है उन अपराधियों के लिए। भारतीय जनता पार्टी लोकतांत्रिक प्रक्रिया है हमारे यहाँ कि केंद्रीय नेतृत्व पर्यवेक्षक भेजेंगे, पर्यवेक्षक आएंगे, विधायकों से बात करेंगे और उसके बाद वो अपनी राय केंद्रीय नेतृत्व को बताएंगे और उसके बाद निर्णय होगा कि किसको ये काम दिया जाना है। सद्गुरुः जग्गी वासुदेवः विद्यार्थिभिः सह अधिपरीक्षं चर्चां विहितवान्। असौ विद्यार्थिभ्यः जीवनस्य प्रत्येकपरीक्षया सह संघर्षस्य सन्देशम् अथ योगध्यानयोः शिक्षामपि प्रदत्तवान्। आध्यात्मिकगुरुः जग्गी वासुदेवः परीक्षा पर चर्चा इत्यस्य कार्यक्रमस्य पञ्चमाङ्के स्वानुभवान् प्रतिपादितवान्। तेन बालेभ्यः साफल्यमन्त्रं प्रदाय स्वमस्तिष्के अधिकं बलं न प्रयुज्यम् इति सविशेषं संदिष्टं। तेन उक्तं यत् वस्तुतः स्वपुस्तकानि क्रीडासदृशानि मन्तव्यानि यथा क्रीडनीयं तथैव पठनीयमपि इति। Everybody can sparkle and do things that others cannot imagine. Everybody. Only thing is, because there is no striving, that sparkle doesn't happen. Right now, what you call as school, what you call as education, what you call as examination is about that, the longing to know, making the miracle of your mind sparkle. अथ महाकुंभ संबद्धा वार्ता। प्रयागराजे समायोज्यमाने महाकुंभानुष्ठाने देश विदेशेभ्यः श्रद्धालूनाम् आगमनस्य क्रमः अनवरतरूपेण प्रचलति। एतस्मिन्नेव क्रमे लोकसभाध्यक्षः ओम बिरला इत्यसौ संगमस्थलं प्रयागराजं सम्प्राप्य पुण्यावगाहनं सम्पादितवान्। अत्रावसरे ओम बिरला इत्यसौ उक्तवान् यत् भारतस्य आध्यात्मिकसंस्कृतेः आस्थायाः च महाकुम्भः एषः इति। तेन कथितं यत् अनेकेभ्यः वर्षेभ्यः महाकुम्भं प्रति अस्माकम् अगाधास्था अस्ति इति। केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरेण समायोज्यमानः चतुर्दिवसीयः तृतीयः अखिल भारतीय रूपक महोत्सवः सम्पन्नः, यत्र केन्द्रीय संस्कृत विश्वविद्यालयस्य परिसराः अथ देशस्थाः अन्याः संस्कृतसंस्थाः अपि स्वस्वरूपक प्रस्तुत्यनुगुणं नाट्याभिनयगतां प्रतिभां प्रादर्शयन्। अत्र 21 प्रस्तुतयः समेषाम् आकर्षणकेन्द्रत्वम् अभजन्त।
रूपकमहोत्सवे तस्मिन् केन्द्रीयसंस्कृतविश्वविद्यालयस्य भोपालपरिसरीयेण दलेन अभिनीतं पल्लीकमलम् इति रूपकं प्रथमक्रमम् अलङ्कृतवत्। केन्द्रीयसंस्कृतविश्वविद्यालयस्यैव राजीवगान्धिपरिसरीयेण दलेन प्रस्तुतं वासन्तिकस्वप्नं द्वितीयस्थानं व्यभूषयत्। अत्र कविकुलगुरुकालिदाससंस्कृतविश्वविद्यालयस्य विकसतु एषा कलिका इत्याख्यं रूपकम् अथ च केन्द्रीयसंस्कृतविश्वविद्यालयस्य गुरुवायूरुपरिसरीयदलस्य सुशीला इत्याख्यं रूपकं युगपत् तृतीयस्थानं समार्जयताम्। वस्तुतः अत्र न नाटकानाम् एव प्रत्युत रूपकाणाम् अनेकप्रकाराः अपि अधिमञ्चं प्रस्तुतः जाताः। जय जय शंकर जय त्रिपुरारी, जय जय शंकर जय त्रिपुरारी, जय अध पुरुष जयति अधुनारी, आध धवल तनु अध तंगोर, आध सहज कुच आध कठोर, आध हड़माल आध चानन शोभे आध विभूति, आध चेतन मति आध भोर, आध पटोर आध मुंज डोर, आधा योग आधा भोग विलास, आधा विधन आधा नगवास, आधा चंद आधा सिंदूर आधा बिरो आधा जग शोभा, अनेक विनंदन विधता डाली, एक माटल एक पराली, माटल एक पराली, माटल एक पराली। मध्यप्रदेशस्य राजधान्यां केन्द्रीयसंस्कृतविश्वविद्यालयस्य भोपालपरिसरेण समायोजितस्य चतुर्दिवसीयस्य अखिलभारतीयरूपकमहोत्सवस्य एतस्य संयोजकत्वं भजमानः प्रोफेसर नीलाभ तिवारी इत्यसौ तावत् आयोजितस्य महोत्सवस्य एतस्य वैशिष्ट्यं निरूपितवान्। पैराडैम शिफ्टिंग कालः वर्तते। केवलं शास्त्रस्य रटनं संकीर्तनं संरक्षणम् एव न, तेन सह शास्त्रप्रयोगमाध्यमेन सामाजिकसमस्यानां समाधानमपि, विद्यमानसमस्यानां समाधानमपि करणीयम्। अतः अयं रूपकमहोत्सवः तथा प्रयोगान् प्रदर्शितवन्तः, तथा रूपकाणि अत्र प्रदर्शितानि येन सामाजिकसमस्यानां समाधानाय उपायाः आसन्, यत्र उपायाः वर्णिताः। अत्र सहस्रदर्शकाः प्रतिदिनम् अस्य रूपकमहोत्सवस्य लाभं स्वीकृतवन्तः। 250 संस्कृतयुवानः संस्कृतनाट्यशास्त्रम् अधीत्य रूपकाणां भारतीयदृष्ट्या, यूरोपियन् दृष्ट्या, पार्सी थियेटर् दृष्ट्या न, अपि तु भरतमुनिकृतनाट्यशास्त्रदृष्ट्या रूपकाणां प्रदर्शनम् आचरितवन्तः। तेन सह 50 योग्याः कलाकाराः, कलासाधकाः अत्र स्वकीय संस्कृतकलासाधनां प्रदर्शितवन्तः। तत्र चिदाकाशकलालयस्य भाणकं वा स्यात्, संस्कृतरङ्गं चेन्नै इत्यस्य भगवद्जुकीयं वा स्यात्, तत्र ध्रुपदगायनं वा स्यात्, तथा बहुविध प्रदर्शनं, निमाडी, बुन्देली इत्यादीनां लोककलानामपि प्रदर्शनम् आसीत्। अत्र विशिष्टः एकः अंशः आसीत् यत् संस्कृतेन सह यथा पूर्वं प्राकृतभाषायाः प्रयोगः भवति स्म, तथा अस्मिन् पर्याये स्वक्षेत्रस्य क्षेत्रीयभाषाः, भारतीयभाषाः प्राकृतरूपेण अत्र प्रयुक्ताः। अतः बहुषु क्षेत्रेषु, बहुषु अंशेषु अयं रूपकमहोत्सवः अद्वितीयः, अनुपमः। जर्मनी देशस्य म्यूनिक् सम्मेलने संयुक्तराज्यामेरिकादेशस्य उपराष्ट्रपतिः जे.डी. वेन्स् इत्येषः रशिया यूक्रेन देशयोः सङ्घर्षं समापयितुं यूक्रेन देशस्य राष्ट्रपतिं वोलोदिमिर् जेलेन्स्की इत्येतं सम्मिलितवान्। अत्रावसरे उपराष्ट्रपतिः जे.डी. वेन्स् इत्येषः जेलेन्स्की इत्येतम् उक्तवान् यत् सः उभयोः देशयोः मध्ये शान्तिमिच्छति। यूक्रेन देशस्य राष्ट्रपतिना वोलोदिमिर् जेलेन्स्की इत्येतेन रशिया यूक्रेन देशयोः युद्धं समापयितुं कस्याश्चिदपि वार्तायाः पूर्वं सुरक्षाप्रत्याभूतेः अभ्यर्थना कृता। एतस्मात् उपवेशनात् पूर्वं जेलेन्स्की इत्येषः उक्तवान् यत् असौ रशिया देशस्य राष्ट्रपतिं व्लादिमिर् पुतिन् इत्येतं व्यक्तिगतरूपेण तदा एव मेलिष्यति यदा संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिना डोनाल्ड् ट्रम्प् इत्येतेन सह एकां सामान्ययोजनाम् आलक्ष्य चर्चा विधास्यते। जेलेन्स्की इत्येतस्य मतमस्ति रशिया यूक्रेन देशयोः सङ्घर्षं समापयितुं डोनाल्ड् ट्रम्प् इत्येतस्य भूमिका महत्त्वपूर्णा भवितुं शक्नोति इति। एतन्मध्ये यूक्रेन सङ्घर्षविषयं समालक्ष्य रशिया संयुक्तराज्यामेरिकादेशयोः मिथः सऊदी अरेबिया इत्यत्र संवादः स्यात्। यूक्रेन पक्षतः तावत् उक्तं गतं यत् संवादार्थम् आमन्त्रणं नहि, रणनीतिकसहभागिभिः सह परामर्शात् परमेव संवादक्रमः आरभेत इति।
एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।